अस्यादित्यहृदयस्तोत्रमन्त्रस्य अगस्त्यऋषि अनुष्टुप्छन्दहादित्यहृदयभूतो भगवान् ब्रह्मादेवता। जयतु जयतु सूर्यमण्डलाधिपतिमं जयतु जयतु दिनकरं जयतु जयतु भास्करं जयतु जयतु रविं जयतु जयतु दिवाकरं जयतु जयतु मार्तण्डं जयतु जयतु सप्ताश्वं जयतु जयतु सहस्ररश्मि स्तोत्रम् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्या प्रवीद्रामं गरस्त्यो भगवान् ऋषि राम राम महाबाहो शिन्पुय्यमं सनातनम् येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपन्नित्यमक्षय्यं परमं शिवम् सर्वपत्राशमनं शस्त्राणां सर्वमङ्गलम् प्रदीपनं रश्मिमन्तं नृत्यं पदं खण्डितम् अचिन्त्यमप्रमेयात्मन् रूपं भगवतो हरे ब्रह्मा विष्णुर्हयग्रीवो मित्रो वरुण एव च हंसस्तं शुचिर्देव सविता त्वं विवस्वान् तन्मित्रो वरुणः सोमो ह्यपस्त्वं ज्योतिरेव च तथा च रश्मिमान् भानुर्हस्करदिवाकरः सप्त सप्त्यर्चिषां भर्ता तपनो भास्करस्तथा सर्वरश्मिस्तमोघ्नोऽयं तपनोऽथ गभस्तिमान् जगतामादिरदित्यः सर्वभूतहृदि स्थितः आदित्यं सर्वभूतानां नित्ययोगं प्रपद्यते सहस्रांशुं शतैः पुण्ये सर्वपापविनाशनम् यत्तत् पठते नित्यं स्तोत्रं परमपावनम् तस्य सर्वं भवेत् सिद्धं धनधान्यं यशो जयम्